द्विपञ्चाशः सर्गः गङ्गातरणं। प्रभातायान्तु शर्वर्यां पृथुवक्षा महायशाः उवाच रामः सौमित्रिं लक्ष्मणं शुभलक्षणं। भास्करोदयकालोऽसौ गता भगवती निशा असौ सकृष्णो व्यगः कोकिलस्तात कूजति। बर्हिणानां च निर्घोषः श्रूयते न दतां मने तरामजाह्नवीं सौम्य शीघ्रगां सागरङ्गमां विज्ञाय रामस्य वचः सौमित्रिर्मित्रनन्दनः गुहमामन्त्र्य सूतञ्च सोत्तिष्ठद्भ्रातुरग्रतः स तु रामस्य वचनं निशम्य प्रतिगृह्य च स्थपतिस्तूर्णमाहूय सचिवानिदमब्रवीत् अस्य वाहनसंयुक्तां कर्णग्राहवतीं शुभां सुप्रतारां दृढां तीर्थे शीघ्रं नावमुपाहर तन्निशम्य गुहादेशं गुहामात्यगणो महान् उपोह्य रुचिरां नावं गुहाय प्रत्यवेदयत् ततस्य प्राञ्जलिर्भूत्वा गुहो राघवमब्रवीत् उपस्थितयन्नौ हृद्देव भूयः किं करवाणि ते तवामरसुतप्रख्य तर्तुं सागरगां नदीं नौर्यं पुरुषव्याघ्र तान् त्वमारोह सुव्रता अथोवाच महातेजा रामो गुहमिदं वचः कृतकामोऽस्मि भवता शीघ्रमारोप्यतामिति ततः कालापान् सन्नह्य खड्गो बद्ध्वा च धन्विनो जग्मतुर्येन तौ गङ्गां सीतया सह राघवौ राममेवं तु धर्मज्ञमुपगम्य विनीतवत् किमहं करवाणीति सूतः प्राञ्जलिरब्रवीत् ततोऽब्रवीत् दाशरथिः सुमन्त्रं स्पृशन् करेणोत्तमदक्षिणेन सुमन्त्रशीघ्रं पुनरेव याहि राज्ञः सकाशे भव चाप्रमत्तः निवर्तस्त्वेत्युवाचैनमेतावद्धि मम रथं विहाय पद्भ्यां तु गमिष्यामो महावनम् आत्मानं त्वभ्यनुज्ञातमैक्ष्वायातस्य सारथिः सुमन्त्रः पुरुषव्याघ्रमैक्ष्वाकमिदमब्रवीत् नातिक्रान्तमिदं लोके पुरुषेणेह केनचित् तव सुभ्रातृभार्यस्य वासः प्रकृतवद्वने न मन्ये ब्रह्मचर्येऽस्ति स्वधीते वा फलोदयः मार्दवार्जवयोर्वापि त्वाञ्चेद्व्यसनमागतं सह राघववैदेह्या भ्रात्रा चैव वने वसन् सङ्गतिं प्राप्य सेवीर त्रीन् लोकांस्तु जयन्निव वयं खलु हता नाम यत्त्वायाप्युपवञ्चिताः कैकेय्या वाशमेष्यामः पापाय दुःखभागिनः इति ब्रुवन्नात्मसमं सुमन्त्रः सारथिस्तथा दृष्ट्वा दुर्गतं रामं दुःखार्तो रुरुदे चिरं ततस्तु विगते बाष्पे सूतं स्पृष्टोत्कं शुचिं रामस्तु मधुरं वाक्यं पुनः पुनरुवाचितम् इक्ष्वाकूणां त्वया तुल्यं सौहृदं नोपलक्ष्ये यथा दशरथो राजा मान्न शोचेत् तथा कुरु शोकोपहतचेताश्च वृद्धश्च जगदीपतिः कामभारावसन्नश्च तस्मादेतद्ब्रवीमि ते यद्यदाज्ञापयेत् किञ्चित् स महात्मा महीपतिः कैकेय्याः प्रियकामार्थं कार्यं तदविशङ्कया एतदर्थं हि राज्यानि प्रशासति नराधिपाः यदेषां सर्वकृत्येषु मनो मे प्रतिहन्यते यद्यथा स महाराजो नालीकमधिगच्छति न च ताम्यतिदुःखेन सुमन्त्र कुरु तत्तथा अदृष्टदुःखं राजानं वृद्धमार्यं जितेन्द्रियं ब्रूयास्त्वम् अभिवाद्यैव मम हेतोरिदं वचः नैवाहमनुशोचामि लक्ष्मणो न च मैथिली अयोध्यायाश्च्युताश्चेति वने वत्स्यामहेति च चतुर्दशसु वर्षेषु निवृत्तेषु पुनः पुनः लक्ष्मणं मां च सीतां च द्रक्ष्यसि क्षिप्रमागतान् एवमुक्त्वा तु राजानं मातरं च सुमन्त्रमे अन्याश्च देवीः सहिताः कैकेयी च पुनः पुनः आरोग्यं ब्रूहि कौसल्यामाथ पादाभिवन्दनं सीताया मामाचार्यस्य वचनान् लक्ष्मणस्य च ब्रूयाश्च हि महाराजं भरतं क्षिप्रमानया आगतश्चापि भरतः स्थाप्यो नृपमते पदे भरतं च परिष्वज्य यौवराज्येऽभिषिच्य च अस्मत् सन्तापजं दुःखं न त्वाम् अभिभविष्यति भरतश्चापि वक्तव्यो यथा राजनिवर्तसे तथा मातृषु वर्तेथाः सर्वास्वेवाविशेषतः यथा च तव कैकेयी सुमित्रा च विशेषतः तथैव देवी कौसल्या मम माता विशेषतः तातस्य प्रियकामेन यौवराज्यमवेक्षत लोकस्योरुभयोः शक्यं नित्यदा सुखमेधितुं निवर्त्यमानो रामेण सुमन्त्रशोककर्षितः तत्सर्वं वचनं श्रुत्वा स्नेहात् काकुत्स्थमथा ब्रवीत् यदहं नोपचारेण ब्रूयां स्नेहादविक्लवं
भक्तिमानति तद्वाक्यं त्वं क्षन्तुमर्हसि कथं हि त्वद्विनीनोऽहं प्रतियास्यामि तां पुरीं तावद्वियोगेन पुत्रशोकाकुलामिव सुराममपि तावन्मे रथं दृष्ट्वा तदा जनः विना रामं रथं दृष्ट्वा विधीयेर्तापि सा पुरी दैन्यं हि नगरी गच्छेत् दृष्ट्वा शून्यमिमं रथं सूतावशेषं स्वं सैन्यं हतवीरमिहावहे दूरोऽपि निवसन्तं त्वां मानसोऽग्नाग्रतस्थितं चिन्तयन्तोऽद्य नूनं त्वं निराहाराः कृताः प्रजाः दृष्टं तद्धि त्वया राम यादृशं त्वत्प्रवासने प्रजानां सङ्कुलं वृत्तं त्वच्छोकक्लान्तचेतसाम् आर्तनादो हि यः पौरैरुन्मत्तस्त्वत्प्रवासने सरथं मां निशाम्यैव कुर्युः शतगुणं ततः अहं किञ्चापि वक्ष्यामि देवीं तव सुतो मया नीतोऽसौ मातुलकुलं सन्तापं मां कृथा इति असत्यमपि नैवाहं ब्रूयां वचनमीदृशं कथमप्रियमेवाहं ब्रूयां सत्यमिदं वचः माम तावन्नियोगस्थात् त्वद्बन्धुजनवाहिनः कथं रथं त्वया हीनं प्रवक्षन्ति हयोत्तमाः तन्न शक्ष्यामहं गन्तुमयोध्यां त्वद्ऋते नघा वनवासानुयानाय मामनुज्ञातुमर्हसि यदि मे याचमानस्य त्यागमेव करिष्यसि सरथोऽग्निं प्रवेक्ष्यामि त्यक्तमात्रैः त्वया भविष्यन्ति वने यानि तपोविघ्नकराणि ते रथेन प्रतिभादिष्ये तानि सत्त्वानि राघव त्वत्कृतेन मया वाप्तं रथचर्याकृतं सुखम् आशंसे त्वत्कृतेनाहं वनवासकृतं सुखम् प्रसीदेच्छामि तेरण्ये भवितुं प्रत्यनन्तरः प्रीत्या भीतमिच्छामि भव मे प्रत्यनन्तरः इमे चापि हयावीर यदि ते वनवासिनः परिचर्यां करिष्यन्ति प्राप्स्यन्ति परमां गतिं तव शुश्रूषणं मूर्ध्ना करिष्यामि वने वसन् अयोध्यां देवलोकं वा सर्वथा प्रजयाम्यहं न हि शक्या प्रवेष्टुं सा ममायोध्या त्वया विना राजधानी महेन्द्रस्य यथा दुष्कृतकर्मणा वनवासे क्षयं प्राप्ते ममैष हि मनोरथः यदनेन रथेनैव त्वां वहेय पुरीं पुनः चतुर्दश हि वर्षाणि सहितः स त्वया वने क्षणभूतानि यास्यन्ति शतसङ्ख्यान्यतोऽन्यथा भृत्यवत्सलतिष्ठन्तं भर्तृपुत्रगते पथि भक्तं भृत्यं स्थितं स्थित्वां त्वन्न मां हातुमर्हसि एवं बहुविधं दीनं याचमानं पुनः पुनः रामो भृत्यानुकम्पितो सोमन्त्रमिदमब्रवीत् जानामि परमां भक्तिं मयि ते भर्तृवत्सलः शृणु चापि यदर्थं त्वां प्रेषयामि पुरीमितः नगरीं त्वां गतं दृष्ट्वा जननी मे यवीयसि कैकेयी प्रत्ययं गच्छेदिति रामो वनं गतः परितुष्टा हि सा देवी वनमासङ्गते मयि राजानं नादिशङ्केत मिथ्यावादिति धार्मिकम् एष मे प्रथमः कल्पो यदम्बा मे यवीयसि भरतारक्षितं स्फीतं पुत्रराज्यमवाप्नुयात् मम प्रियार्थं राज्ञश्च सरथस्थं पुरीं व्रज सन्दिष्टश्चासि यानर्थांस्तान् ब्रूयास्तथा तथा इत्युक्त्वा वचनं सूतं सान्त्वयित्वा पुनः पुनः गुहं वचनमक्लीबो रामो हेतुमदब्रवीत् नेदानीं गुहयोग्योऽयं वासो मे सजने वने अवश्यं ह्याश्रमेवासः कर्तव्यस्तद्गतो विधि सोऽहं गृहीत्वा नियमं तपस्विजनभूषणं हितकामः पितुर्भूयः सीताया लक्ष्मणस्य च जटाः कृत्वा गमिष्यामि न्यग्रोधक्षीरमानया तत्क्षीरं राजपुत्राय गुहक्षिप्रमुपाहरत् लक्ष्मणस्यात्मनश्चैव रामस्तेनाकरोज्जटाः दीर्घबाहुर्नरव्याघ्रो जटिलत्वमधारयत् तौ तदा चीरवसनौ जटामण्डलधारिणौ अशोभेतामृषिसमौ भ्रातरौ रामलक्ष्मणौ ततो वैखानसम्मार्गमासीत् सः लक्ष्मणः व्रतमादिष्टवान् रामः सहायं गुहमब्रवीत् अप्रमत्तो बले कोशे दुर्गे जनपदे तथा भवेत्था गुहराज्यं हि दुरारक्षतमं मतम् ततस्तं समनुज्ञाय गुहमिक्ष्वाकुनन्दनः जगामतूर्णमव्यग्रः सभार्यः सह लक्ष्मणः
स तु दृष्ट्वा नदीतीरे नावमिक्ष्वाकुनन्दनः तितिषुः शीघ्रगां गङ्गामिदं लक्ष्मणमब्रवीत् आरोहत्वं नरव्याघ्र स्थितां नावमिमां शनैः सीतां चारोपयान् वक्षं प्रतिगृह्य मनस्विनीं सभ्रातुः शासनं श्रुत्वा सर्वमप्रतिकूलयन् आरोप्य मैथिलीं पूर्वमारुरोहात्मवांस्ततः अथारुरोह तेजस्वी स्वयं लक्ष्मणपूर्वजः ततो निषादाधिपतिर्गुहे ज्ञाति न चोदयत् राघवोऽपि महातेजा नावमारुह्यतान्ततः ब्रह्मवत्क्षत्रवच्चैव जजाप हितमात्मनः आचम्य च यथाशास्त्रन्नदीतां सहसीतया प्राणमत् प्रीतिसमृष्टो लक्ष्मणश्चामितप्रभः अनुज्ञाय सुमन्त्रं च सबलं चैव तङ्गुहम् आस्थाय नावं रामस्तु चोदयामास नाविकान् तातस्तैश्चोदिता सानोः कर्णधारसमाहिता शिवस्भ्य वेगाभिहता गङ्गासलिलमध्यगात् मध्यन्तु समनुप्राप्य भागीरथ्या स्वनिन्दिता वैदेही प्राञ्जलिर्भूत्वा तान्नदीमिदमब्रवीत् पुत्रो दशरथस्यायं महाराजस्य धीमतः निदेशं पारयित्वेमं गङ्गे त्वदभिरक्षितः चतुर्दशै वर्षाणि समग्राण्युष्य कानने भ्रात्रा सह मया चैव पुनः प्रत्यागमिष्यति ततस्त्वां देवि सुभगे क्षेमेण पुनरागता यक्ष्ये प्रमुदिता गङ्गे सर्वकामसमृद्धिनी त्वं हि त्रिपथगा देवि ब्रह्मलोकं समीक्षसे भार्या चोदधिराजस्य लोकेऽस्मिन् सम्प्रदर्श्यसे सत्त्वां देवि नमस्यामि प्रशंसामि च शोभने प्राप्तराजे नरव्याघ्रे शिवेन पुनरागते गवां शतसहस्राणि वस्त्राण्यन्नं च पेशलं ब्राह्मणेभ्यः प्रदास्यामि तव प्रियचिकीर्षया सुराजघटसहस्रेण मांसभूतौ धनेन च यक्ष्ये त्वां प्रयुता देवि पुरीं पुनरुपागता यानि त्वत्तीरवासीनि दैवतानि वसन्ति च तानि सर्वाणि यक्ष्यामि तीर्थान्यायतनानि च पुनरेव महाबाहुर्मया भ्रात्रा च सङ्गतः अयोध्यामनवासात्तु प्रविशन्त्वनघो नघे तथा सम्भाषमाणा सा सीता गङ्गामनिन्दिता दक्षिणं तीरं क्षिप्रमेवाभ्युपागमत् तीरं तु समनुप्राप्य नावं हित्वा नरषभः प्रातिष्ठत सह भ्रात्रा वैदेह्या च परन्तपः अथाब्रवीन्महाबाहुः सुमित्रानन्दवर्धनं भव संरक्षणार्थाय सजने विजनेऽपि वा अवश्यं रक्षणं कार्यमदृष्टे विजने वने अग्रतो गच्छ सौमित्रे सीता त्वामनुगच्छतो पृष्ठतोऽहं गमिष्यामि त्वां च सीतां च पालयन् अन्योन्यस्येह नो रक्षा कर्तव्या पुरुषश्रमा न हि तावदतिक्रान्ता सुकरा काचन क्रिया अद्य दुःखं तु वैदेही वनवासस्य वेत्स्यति प्रनष्टजनसम्बाधं क्षेत्रारामविवर्जितं विषमं च प्रपातं च वनं ह्यद्य प्रवेक्षति श्रुत्वा रामस्य वचनं प्रतस्थे लक्ष्मणो कृतः अनन्तरं च सीताया राघवो रघुनन्दन गतं तु गङ्गा परपारमाशु रामं सुमन्त्रः प्रततं निरीक्ष्य अध्वप्रकर्षाद्धिनिवृत्तदृष्टिर्मुमोच बाष्पं यथितस्तपस्वी स लोकपालप्रतिमप्रभावस्तीर्त्वा महात्मा वरदो महानदीं ततः समृद्धां शुभसस्यमालिनः क्रमेण वत्सान् मुदितानुपागमत् तौ तत्र हत्वा चतुरो महामृगान् वराहमर्षं पृषतं महारुरम् आदाय मेध्यं त्वरितं बुभुक्षितौ वासाय कुल्ये ययतुर्वनस्पतिम् इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे गङ्गावतरणं नाम 53 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।